शार्दूल कर्तव्य दैव मनिक कौसल्या सुप्रजा राम पूर्व संध्या प्रवर्तते उत्तिष्ठ नर शार्दूल दैवमानिकं दैव मनिक गोविंद उत्तिष्ठ गरुड़ज उत्तिष्ठ कमलाकांतलोक्यम मंगल कुरु उत्तिष्ठोत्तिष्ठ गोविंद गरुडध्वज उत्तिष्ठ कमला कान्त त्रैलोक्यं मङ्गलं कुरु मातः समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि दान शीले दानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम् समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्री, श्री वेंकटेश दैदे तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते ऋषशैलनाथ दयिते दयानिधे अत्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः तव सुप्रभातम्

दिव्य गृशे खर विभो तव सुप्रभात उन्मीय नेत्रयुग मुतम पंचरस्था कदली फल पायसानी भूप्वा सलीलमथ के लिएशुका पठती विभो तव तंत्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसकृत्करचाररम्यं शेषाद्रिशेखरविभो तव सुप्रभातम् बृङ्गावरी च मकरन्दरसानुविद्धनकारगीतनिनदैः सह सेवनाय निर्यात्युपात सरसी कमलोदे शेषाद्रिशेखर विभो तव शेषादृशे खर विभूतवसु प्रभातं पद्मेशमित्रशतपत्र गतालिवर्गाः हर्तुं श्रियम्बुवलयस्य निजाङ्गलक्ष्म्या वेरीनादमिव बिभ्रति तीव्रनादम् शेषादृशे खर विभो तवसु